चक्षुर्रशनं च रशनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तः स्थितं वापि भुञ्जाना वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनः पश्यन्त्यात्मन्यवस्थितम् यतन्तो प्रकृतात्मान नैन पश्यन्त्यचेतसः यदादित्यं गतो तेजो जगद्भासो यतेऽखिलम् यच्चन्द्रोमसि यच्चाग्नौ तत्तेजं विद्धि मामकम् कामाविश्यश्च भूतानि धारयामह्यमोजसा पुष्पामि चौषधी शर्वा सोम भूत्वा रसात्मकः अहं वैश्वानरं भूत्वा प्राणिनां देहमाश्रितः प्राणोपानो समायुक्तः पञ्चामन्नः चतुर्विधम् अवश्य चाहं तुदिसन्न विष्णो मतः श्रुतिज्ञानः पोहनं च वेदैश्च सर्वैः रहमेव वेद्यो वेदान्तकृतवे विदे वेदजाहम्